చిదంబరాన్ని దర్శించిన కాశీలో మరణించిన తిరువార్లో జన్మించిన కలిగే మోక్షప్రాప్తి అరుణాచల శివ అనే పేరును ఉచ్చరించినా చాలు ముక్తి లభిస్తుంది ఓం అరుణాచలేశ్వరాయ నమ అరుణాచలాష్టకం దర్శనాధప్రసదసి जननात् कमलालये काश्यान्तु मरणान्मुक्तिः स्मरणात् अरुणाचले करुणापूरितापाङ्गं शरणागतवश्चलं तरुणेन्दुजटामौलिं स्मरणात् अरुणाचलम् समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणातरुणाचलम् काञ्चनप्रतिमाभासं वाञ्छितार्धफलप्रदम् मां च रक्षसुराध्यक्षम् स्मरणात् अरुणाचलम् बद्धचन्द्रजटाजूटम् अर्धनारीकलेभरं वर्धमानदयाम्भोदिम् स्मरणात् अरुणाचलम् काञ्चनप्रतिमाभासम् सूर्यकोटिसमप्रभम् भद्धव्याघ्रपुरी ध्यानम् स्मरणात् अरुणाचलम् शिक्षयाखिलदेवारी भक्षितक्ष्वेलखन्धरम् रक्षयाखिलभक्तानां स्मरणात् अरुणाचलम् अष्टभूतिसमायुक्तम् इष्टकामफलप्रदम् शिष्टभक्तिसमायुक्तान् स्मरणात् अरुणाचलम् विनायकसुराध्यक्षम् विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणात् अरुणाचलं मन्दारमल्लिकाजातिकुन्दचम्पकपङ्कजै इन्द्रादिपूजितां देवी स्मरणात् अरुणाचलम् सम्पकरं पार्वतीशं सूर्यचन्द्राग्निलोचनम् मन्दस्मितमुखाम्भोजम् स्मरणात् अरुणाचलम् इति श्री अरुणाचलाष्टकम् सम्पूर्णम्